श्रीगणेशाय नमः। श्रीलक्ष्मीनारायणस्तोत्रम्। शतव्रतक्षेत्रललामभूतो बाहासरित्तिरविराजमानः मखिप्रकृष्टो ह्यर्षाणि पालै नारायणो यद्विभाति लक्ष्म्या आत्रेयगोत्राम्बुधिपूर्णचन्द्रैः आचारशीलैरभितो वरिष्ठैः आशास्यमानः परिभक्तियुक्तैः नारायणो भाति सहैव लक्ष्म्या श्रीवैष्णवाग्रेसरमाननीयाः आचार्यवर्या जगति प्रसिद्धाः सत्सम्प्रदाया वनबद्धदीक्षा त्वया प्रदत्ता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवाफलमामनन्ति अस्तोकदिव्याध्वरवेदि भोग्ये जानिग्रहारे तव भाग्यमेतत् इष्टार्थसिद्धैर्भवतोपदिष्ट मिष्टादिकं भूरि कृतं हि यत्र यज्ञो हि नारायणनामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रैकजने प्रकृष्टाः द्विजत्वं प्रतिपद्यमाना भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायणत्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवीक्षसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थले चापि विभाति सुस्था ततोऽभिजाता वसतोऽग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्चोत्तराचोत्तमतां प्रणीता यज्ञैर्हि सञ्जय किल यायजूकै अत्रन्वयान्वयवित्वदग्रै सुस्वध्वरैराध्वरवेददीप्रैः श्रीवादिहंसाम्बुधसूर्यवर्य वंशावतंसै किल विप्रवर्यै श्रीश्रीनिवासाध्वरिभिः प्रतिष्ठां प्राप्तोऽग्रहारो ह्यर्षाणि पालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्य चिराय नारायण सन्निधस्व यं पयं प्राह्वयते स्मृष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजोऽप्ययदीक्षितोऽसौ कूटस्थ एवाभवदत्रिगोत्रे कल्याणकुल्याकमनीययूपः कार्श्यं कुतः प्रापन वेद्मि तत्त्वं क्षमस्व सर्वानपराधवर्गान् ऋद्धे समीक्ष्वाशुधाकटाक्षात् कल्याणकुल्यामृतवाहिनीशात् यूपः समुच्छायमुपेतु भूयः त्वदीयधामोज्ज्वलतामुपेयात् आराधनन्ते नवतां प्रदद्यात् काञ्ची घटाम्बित्यभिधानभाजः श्रीवेङ्कटाचार्यमुखाः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभाषि दभ्रेतरेधामनिवर्धमानो दभ्रं परं धाम समश्रितोऽसि अदभ्रदृष्टा स्वयमेधमानः भद्राणि नारायण संविधेयाः
विधि प्रणीते सुभगेष्वमेधे समुद्भवन् श्यामलहव्यवाह अस्तु कभोग्याध्वरहव्यभोक्ता नयत्यहूतान् स्वपुरं स्म देवः कलिप्रदुष्टा कवयो विनष्टा कल्याणकुल्याप्यमृतेन हीना जातस्य दूरे सुखजीवकाये परन्तु नारायण सुस्थिरोऽसि पूतोग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा पूता वयं ग्रामसुनामधृत्या वशीम नारायण ते कटाक्षे श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामस्य समृद्धिं सकलामुपैतु देवत्समाराधन संप्रहिष्टः अभीष्टदायी सततं विभातु अत्रन्वयाये जनमेत्यसेवा रतेन मावासरधुत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि श्रीविष्णोः सतनाम स्तोत्रम् नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णु मनन्तमजमव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णु मानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलीक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुं इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णु सायुज्यमवाप्नुयात् चन्द्रायण सहस्राणि कन्यादानि शतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः शतव्रतक्षेत्रललामभूतो बाहासरित्तिरविराजमानः
मखिप्रकिष्टो ह्यर्षाणि पालै नारायणो यद्विभाति लक्षम्या आत्रेयगोत्राम्बुधिपूर्णचन्द्रैः आचारशीलैरभितो वरिष्ठैः आशास्यमानः परिभक्तियुक्तैः नारायणो भाति सहैव लक्षम्या श्रीवैष्णवाग्रे शरमाननीयाः आचार्यवर्या जगति प्रसिद्धाः सत्सम्प्रदाया वनबद्धदीक्षा त्वया प्रदत्ता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवाफलमामनन्ति अस्तोकदिव्याध्वरवेदि भोग्ये जानिग्रहारे तव भाग्यमेतत् इष्टार्थसिद्धैर्भवतोपदिष्ट मिष्टादिकं भूरि कृतं हि यत्र यज्ञो हि नारायणनामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रैकजने प्रकृष्टाः द्विजत्वं प्रतिपद्यमाना भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायणत्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवीक्षसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थले चापि विभाति सुस्था ततोऽभिजाता वसतोऽग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्चोत्तराचोत्तमतां प्रणीता यज्ञैर्हि सञ्जय किल यायजूकै अत्रन्वयान्वयवित्वदग्रै सुस्वध्वरैराध्वरवेददीप्रैः श्रीवादिहंसाम्बुधसूर्यवर्य वंशावतंसै किल विप्रवर्यै श्रीश्रीनिवासाध्वरिभिः प्रतिष्ठां प्राप्तोऽग्रहारो ह्यर्षाणि पालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्य चिराय नारायण सन्निधस्व यं पयं प्राह्वयतस्मिहृष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजोऽप्ययदीक्षितोऽसौ कूटस्थ एवाभवदत्रिगोत्रे कल्याणकुल्याकमनीययूपः कार्श्यं कुतः प्रापन वेद्मि तत्त्वं क्षमस्व सर्वानपराधवर्गान् ऋद्धे समीक्ष्वा कटाक्षात् कल्याणकुल्यामृतवाहिनीशात् यूपः समुच्छायमुपेतु भूयः त्वदीयधामोज्ज्वलतामुपेयात् आराधनन्ते नवतां प्रदद्यात् काञ्चे घटाम्बित्यभिधानभाजः श्रीवेङ्कटाचार्यमुखाः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभाषि दभ्रेतरेधामनिवर्धमानो दभ्रं परं धाम समश्रितोऽसि अदभ्रदृष्टा स्वयमेधमानः भद्राणि नारायण संविधेयाः विधिप्रणीते सुभगेष्वमेधे समुद्भवन् श्यामलहव्यवाह अस्तोकभोग्याध्वरहव्यभोक्ता नयत्यहूतान् स्वपुरं स्म देवः
कलिप्रदुष्टा कवयो विनष्टा कल्याणकुल्याप्यमृतेन हीना जातस्य दूरे सुखजीवकाये परन्तु नारायण सुस्थिरोऽसि पूतोग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा पूता वयं ग्रामसुनामधृत्या वशीम नारायण ते कटाक्षे श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामस्य समृद्धिं सकलामुपैतु देवत्समाराधन सम्प्रहिष्टः अभीष्टदायी सततं विभातु अत्रन्वयाये जन्मेत्य सेवा रतेन मावासरधुत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि। श्रीविष्णोः सतनाम स्तोत्रम्। नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुमानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलीक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णु सायुज्यमवाप्नुयात् चन्द्रायण सहस्राणि कन्यादानि शतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः सत्यव्रतक्षेत्रललामभूतो बाहासरित्तिरविराजमानः मखिप्रकिष्टो ह्यर्षाणि पालै नारायणो यद्विभाति लक्ष्म्या आत्रेयगोत्राम्बुधिपूर्णचन्द्रैः आचारशीलैरभितो वरिष्ठैः
आशास्यमानः परिभक्तियुक्तैः नारायणो भाति सहैव लक्ष्म्य श्रीवैष्णवाग्रेशरमाननीयाः आचार्यवर्या जगति प्रसिद्धाः सत्सम्प्रदायावनबद्धदीक्षा त्वया प्रदत्ता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवाफलमामनन्ति अस्तूकदिव्याध्वरवेदि भोग्ये जानिग्रहारे तव भाग्यमेतत् इष्टार्थसिद्धैर्भवतोपदिष्ट मिष्टादिकं भूरि कृतं हि यत्र यज्ञो हि नारायणनामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रैकजने प्रकृष्टाः द्विजा द्विजत्वं प्रतिपद्यमाना भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायणत्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवीक्षसे किम् यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थले चापि विभाति सुस्था ततोऽभिजाता वसतोऽग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्चोत्तराचोत्तमतां प्रणीता यज्ञैर्हि सञ्जय किल यायजूकै अत्रन्वयान्वयवित्वदग्रै सुस्वध्वरैराध्वरवेददीप्रैः श्रीवादिहंसाम्बुधसूर्यवर्य वंशावतंसै किल विप्रवर्यै श्रीश्रीनिवासाध्वरिभिः प्रतिष्ठां प्राप्तोऽग्रहारो ह्यरसाणि पालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्य चिराय नारायण सन्निधस्व यं पयं प्राह्वयतस्मिहृष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजोऽप्ययदीक्षितोऽसौ कूटस्थ एवाभवदत्रिगोत्रे कल्याणकुल्याकमनीययूपः कार्श्यं कुतः प्रापन वेद्मि तत्त्वं क्षमस्व सर्वानपराधवर्गान् ऋद्धे समीक्ष्वा कटाक्षात् कल्याणकुल्यामृतवाहिनीशात् यूपः समुच्छायमुपेतु भूयः त्वदीयधामोज्ज्वलतामुपेयात् आराधनन्ते नवतां प्रदद्यात् काञ्चे घटाम्बित्यभिधानभाजः श्रीवेङ्कटाचार्यमुखाः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभाषि दभ्रेतरेधामनिवर्धमानो दभ्रं परं धाम समश्रितोऽसि अदभ्रदृष्टा स्वयमेधमानः भद्राणि नारायण संविधेयाः विधिप्रणीते सुभगेष्वमेधे समुद्भवन् श्यामलहव्यवाह अस्तूकभोग्याध्वरहव्यभोक्ता नयत्यहूतान् स्वपुरं स्म देवः कलिप्रदुष्टा कवयो विनष्टा कल्याणकुल्याप्यमृतेन हीना जातस्य दूरे सुखजीवकाये परन्तु नारायण सुस्थिरोऽसि पूतोग्रहारो मखजालकृत्या
पूतास्थली सत्पदरेणुपूर्णा पूता वयं ग्रामसुनामधीत्या वशीम नारायण ते कटाक्षे श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामस्य समृद्धिं सकलामुपैतु देवत्समाराधन संप्रहिष्टः अभीष्टदायी सततं विभातु अत्रन्वयाये जनमेत्यसेवा रतेन मावासरधुत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि। श्रीविष्णोः सतनाम स्तोत्रम्। नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णु मनन्तमजमव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भूद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णु मानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलीक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुं इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णु सायुज्यमवाप्नुयात् चन्द्रायणसहस्राणि कन्यादानि शतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः सत्यव्रतक्षेत्रललामभूतो बाहासरित्तीरविराजमानः मखिप्रकिष्टो ह्यर्षाणि पालै नारायणो यद्विभाति लक्षम्या आत्रेयगोत्राम्बुधिपूर्णचन्द्रैः आचारशीलैरभितो वरिष्ठैः आशास्यमानः परिभक्तियुक्तैः नारायणो भाति सहैव लक्षम्या श्रीवैष्णवाग्रे शरमाननीयाः आचार्यवर्या जगति प्रसिद्धाः
सत्सम्प्रदायावनबद्धदीक्षा त्वया प्रदत्ता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवाफलमामनन्ति अस्तूकदिव्याध्वरवेदि भोग्ये जानिग्रहारे तव भाग्यमेतत् इष्टार्थसिद्धैर्भवतोपदिष्ट मिष्टादिकं भूरि कृतं हि यत्र यज्ञो हि नारायणनामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रैकजने प्रकृष्टाः द्विजत्वं प्रतिपद्यमाना भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायणत्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवीक्षसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थले चापि विभाति सुस्था ततोऽभिजाता वसतोऽग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्चोत्तराचोत्तमतां प्रणीता यज्ञैर्हि संजै किल यायजूकै अत्रन्वयान्वयवित्वदग्रै सुस्वध्वरैराध्वरवेददीप्रैः श्रीवादिहंसाम्बुधसूर्यवर्य वंशावतंसै किल विप्रवर्यै श्रीश्रीनिवासाध्वरिभिः प्रतिष्ठां प्राप्तोऽग्रहारो ह्यर्षाणि पालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्य चिराय नारायण सन्निधस्व यं पयं प्राह्वयते स्मृष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजोऽप्ययदीक्षितोऽसौ कूटस्थ एवाभवदत्रिगोत्रे कल्याणकुल्याकमनीययूपः कार्श्यं कुतः प्रापन वेद्मि तत्त्वं क्षमस्व सर्वानपराधवर्गान् ऋद्धे समीक्ष्वाशुधाकटाक्षात् कल्याणकुल्यामृतवाहिनीशात् यूपः समुच्छायमुपेतु भूयः त्वदीयधामोज्ज्वलतामुपेयात् आराधनन्ते नवतां प्रदद्यात् काञ्चे घटाम्बित्यभिधानभाजः श्रीवेङ्कटाचार्यमुखाः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभाषि दभ्रेतरे धामनिवर्धमानो दभ्रं परं धाम समश्रितोऽसि अदभ्रदृष्टा स्वयमेधमानः भद्राणि नारायण संविधेयाः विधिप्रणीते सुभगेष्वमेधे समुद्भवन् श्यामलहव्यवाह अस्तूकभोग्याध्वरहव्यभोक्ता नयत्यहूतान् स्वपुरं स्म देवः कलिप्रदुष्टा कवयो विनष्टा कल्याणकुल्याप्यमृतेन हीना जातस्य दूरे सुखजीवकाये परन्तु नारायण सुस्थिरोऽसि पूतोग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा पूता वयं ग्रामसुनामधृत्या वशीम नारायण ते कटाक्षे श्रीसूक्तहोमेन कृतेन भक्त्या
ग्रामस्य समृद्धिं सकलामुपैतु देवत्समाराधनसम्प्रहिष्टः अभीष्टदायी सततं विभातु अत्रन्वयाये जनमेत्यसेवा रतेन मावासरधुत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि। श्रीविष्णोः सतनाम स्तोत्रम्। नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुमानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुं इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णु सायुज्यमवाप्नुयात् चन्द्रायण सहस्राणि कन्यादानि शतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः सत्यव्रतक्षेत्रललामभूतो बाहासरित्तिरविराजमानः मखिप्रकिष्टो ह्यर्षाणि पालै नारायणो यद्विभाति लक्षम्या आत्रेयगोत्राम्बुधिपूर्णचन्द्रैः आचारशीलैरभितो वरिष्ठैः आशास्यमानः परिभक्तियुक्तैः नारायणो भाति सहैव लक्षम्या श्रीवैष्णवाग्रेसरमाननीयाः आचार्यवर्या जगति प्रसिद्धाः सत्सम्प्रदायावनबद्धदीक्षा त्वया प्रदत्ता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवाफलमामनन्ति
अस्तूकदिव्याध्वरवेदि भोग्ये जानिग्रहारे तव भाग्यमेतत् इष्टार्थसिद्धैर्भवतोपदिष्ट मिष्टादिकं भूरि कृतं हि यत्र यज्ञो हि नारायणनामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रैकजने प्रकृष्टाः द्विजा द्विजत्वं प्रतिपद्यमाना भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायणत्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवीक्षसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था ततोऽभिजाता वसतोऽग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्चोत्तराचोत्तमतां प्रणीता यज्ञैर्हि सञ्जय किल यायजूकै अत्रन्वयान्वयवित्वदग्रै सुस्वध्वरैराध्वरवेददीप्रैः श्रीवादिहंसाम्बुधसूर्यवर्य वंशावतंसै किल विप्रवर्यै श्रीश्रीनिवासाध्वरिभिः प्रतिष्ठां प्राप्तोऽग्रहारो ह्यर्षाणि पालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्य चिराय नारायण सन्निधस्व यं पयं प्राह्वयतेऽस्मिहृष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजोऽप्ययदीक्षितोऽसौ कूटस्थ एवाभवदत्रिगोत्रे कल्याणकुल्याकमनीययूपः कार्श्यं कुतः प्रापन वेद्मि तत्त्वं क्षमस्व सर्वानपराधवर्गान् ऋद्धे समीक्ष्वा कटाक्षात् कल्याणकुल्यामृतवाहिनीशात् यूपः समुच्छायमुपेतु भूयः त्वदीयधामोज्ज्वलतामुपेयात् आराधनन्ते नवतां प्रदद्यात् काञ्चे घटाम्बित्यभिधानभाजः श्रीवेङ्कटाचार्यमुखा कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभाषि दभ्रेतरेधामनिवर्धमानो दभ्रं परं धाम समश्रितोऽसि अदभ्रदृष्टा स्वयमेधमानः भद्राणि नारायण संविधेयाः विधिप्रणीते सुभगेष्वमेधे समुद्भवन् श्यामलहव्यवाह अस्तूकभोग्याध्वरहव्यभोक्ता नयत्यहूतान् स्वपुरं स्म देवः कलिप्रदुष्टा कवयो विनष्टा कल्याणकुल्याप्यमृतेन हीना जातस्य दूरे सुखजीवकाये परन्तु नारायण सुस्थिरोऽसि पूतोग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा पूता वयं ग्रामसुनामधृत्या वशीम नारायण ते कटाक्षे श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामस्य समृद्धिं सकलामुपैतु देवत्समाराधन संप्रहिष्टः अभीष्टदायी सततं विभातु अत्रन्वयाये जनमेत्य सेवा
रतेन मावासरधूत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके। लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि। श्रीविष्णोः सतनाम स्तोत्रम्। नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भूद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुमानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलीक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुं इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णु सायुज्यमवाप्नुयात् चन्द्रायण सहस्राणि कन्यादानि शतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः सत्यव्रतक्षेत्रललामभूतो बाहासरित्तिरविराजमानः मखिप्रकिष्टो ह्यर्षाणि पालै नारायणो यद्विभाति लक्ष्म्या आत्रेयगोत्राम्बुधिपूर्णचन्द्रैः आचारशीलैरभितो वरिष्ठैः आशास्यमानः परिभक्तियुक्तैः नारायणो भाति सहैव लक्ष्म्या श्रीवैष्णवाग्रेशरमाननीयाः आचार्यवर्या जगति प्रसिद्धाः सत्सम्प्रदाया वनबद्धदीक्षा त्वया प्रदत्ता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवाफलमामनन्ति अस्तोकदिव्याध्वरवेदि भोग्ये जानिग्रहारे तव भाग्यमेतत् इष्टार्थसिद्धैर्भवतोपदिष्ट मिष्टादिकं भूरि कृतं हि यत्र
यज्ञो हि नारायणनामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रैकजने प्रकृष्टाः द्विजा द्विजत्वं प्रतिपद्यमाना भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायणत्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवीक्षसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था ततोऽभिजाता वसतोऽग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्चोत्तराचोत्तमतां प्रणीता यज्ञैर्हि सञ्जय किल यायजूकै अत्रन्वयान्वयवित्वदग्रै सुस्वध्वरैरध्वरवेददीप्रैः श्रीवादिहंसाम्बुधसूर्यवर्य वंशावतंसै किल विप्रवर्यै श्रीश्रीनिवासाध्वरिभिः प्रतिष्ठां प्राप्तोऽग्रहारो ह्यर्षाणि पालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधस्व यं पयं प्राह्वयतस्मिहृष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजोऽप्ययदीक्षितोऽसौ कूटस्थ एवाभवदत्रिगोत्रे कल्याणकुल्याकमनीययूपः कार्श्यं कुतः प्राप न वेद्मि तत्त्वं क्षमस्व सर्वानपराधवर्गान् ऋद्धे समीक्ष्वा सुधाकटाक्षात् कल्याणकुल्यामृतवाहिनीशात् यूपः समुच्छायमुपेतु भूयः त्वदीयधामोज्ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात् काञ्ची घटाम्बित्यभिधानभाजः श्रीवेङ्कटाचार्यमुखाः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभाषि दभ्रेतरेधामनिवर्धमानो दभ्रं परं धाम समश्रितोऽसि अदभ्रदृष्टा स्वयमेधमानः भद्राणि नारायण संविधेयाः विधिप्रणीते सुभगेष्वमेधे समुद्भवन् श्यामलहव्यवाह अस्तोकभोग्याध्वरहव्यभोक्ता नयत्यहूतान् स्वपुरं स्म देवः कलिप्रदुष्टा कवयो विनष्टा कल्याणकुल्याप्यमृतेन हीना जातस्य दूरे सुखजीवकाये परन्तु नारायण सुस्थिरोऽसि पूतोग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा पूता वयं ग्रामसुनामधीत्या वशीम नारायण ते कटाक्षे श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामस्समृद्धिं सकलामुपैतु देवत्समाराधन संप्रहिष्टः अभीष्टदायी सततं विभातु अत्रन्वयाये जनमेत्यसेवा रतेन मावासरधुत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं
रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि। श्रीविष्णोः सतनाम स्तोत्रम्। नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुमानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलीक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुं इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमवाप्नुयात् चन्द्रायणसहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः।